देवाय नमः नमो हिरण्यबाहवे सेनान्यदिशाञ्चपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो नमः सर्पिञ्जराय तुचीमते पतीनां पतये नमो नमः बभ्लुषाय विद्याधिने अन्नानां पतये नमो नमो हरिकेशायोपवीतिने दुष्टानां पतये नमो नमः वस्य हेत्ये जगतां पतये नमो नमः राजातताविने क्षेत्राणां पतये नमो नमः सूताय हत्याय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रणे वाणिजाय कक्षाणां पतये नमो नमः भवन्तये बालवस्मृताय औषधीनां पतये नमो नमः उज्जेद्वाचाय क्रसयते भक्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमस्तहमानाय विव्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिने स्तेनानां पतये नमो नमः निषङ्गिनः विशुधिमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्नायूनां पतये नमो नमः विचर्वे प्रचरायारण्यानां पतये नमो नमः सुखाभिभ्यो जिगातुं सद्यो पुष्पतां पतये नमो नमः सुमभ्यो नक्तञ्जलज्जप्रदानां पतये नमो नमः उष्णीशने गिरिचराय कुरुञ्चानां पतये नमो नमः श्रीमद्भ्यो तन्वादिभ्यश्च वो नमो नमः आतन्वालेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयत्यभ्यः प्रतिभ्यश्च वो नमो नमः हस्त्यभ्यः विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अस्पेभ्यो अस्पपतिभ्यश्च वो नमः దేవుని కలిగేస్తే మనం పలవశాల అభిషేకం చేసుకుని